ॐ यानि नक्षत्राणि देव्यान्तरिक्षे अप्सु भूमौ यानि नगेषु दिक्षु प्रकल्पयंश्चन्द्रमा यान्येति सर्वाणि ममैतानि शिवानि सन्तु अष्टाविंशानि शिवानि शग्मानि सहयोगं भजन्तु मे योगं प्रपद्ये क्षेमं च क्षेमं प्रपद्ये योगं च नमो होरातराभ्यामस्तु यानि नक्षत्राणि देव्यान्तरिक्षे अप्सु भूमौ यानि नगेषु दिक्षु प्रकल्पयंश्चन्द्रमा यान्येति सर्वाणि ममैतानि शिवानि सन्तु अष्टाविंशानि शिवानि शग्मानि सहयोगं भजन्तु मे योगं प्रपद्ये क्षेमं च क्षेमं प्रपद्ये योगं च नमो होरातराभ्यामस्तु यानि नक्षत्राणि देव्यान्तरिक्षे अप्सु भूमौ यानि नगेषु दिक्षु प्रकल्पयंश्चन्द्रमा यान्येति सर्वाणि ममैतानि शिवानि सन्तु अष्टाविंशानि शिवानि शग्मानि सहयोगं भजन्तु मे योगं प्रपद्ये क्षेमं च क्षेमं प्रपद्ये योगं च नमो होरातराभ्यामस्तु यानि नक्षत्राणि देव्यान्तरिक्षे अप्सु भूमौ यानि नगेषु दिक्षु प्रकल्पयंश्चन्द्रमा यान्येति सर्वाणि ममैतानि शिवानि सन्तु अष्टाविंशानि शिवानि शग्मानि सहयोगं भजन्तु मे योगं प्रपद्ये क्षेमं च क्षेमं प्रपद्ये योगं च नमो होरातराभ्यामस्तु यानि नक्षत्राणि देव्यान्तरिक्षे अप्सु भूमौ यानि नगेषु दिक्षु प्रकल्पयंश्चन्द्रमा यान्येति सर्वाणि ममैतानि शिवानि सन्तु अष्टाविंशानि शिवानि शग्मानि सहयोगं भजन्तु मे योगं प्रपद्ये क्षेमं च क्षेमं प्रपद्ये योगं च नमो होरातराभ्यामस्तु यानि नक्षत्राणि देव्यान्तरिक्षे अप्सु भूमौ यानि नगेषु दिक्षु प्रकल्पयंश्चन्द्रमा यान्येति सर्वाणि ममैतानि शिवानि सन्तु अष्टाविंशानि शिवानि शग्मानि सहयोगं भजन्तु मे योगं प्रपद्ये क्षेमं च क्षेमं प्रपद्ये योगं च नमो होरातराभ्यामस्तु यानि नक्षत्राणि देव्यान्तरिक्षे अप्सु भूमौ यानि नगेषु दिक्षु प्रकल्पयंश्चन्द्रमा यान्येति सर्वाणि ममैतानि शिवानि सन्तु अष्टाविंशानि शिवानि शग्मानि सहयोगं भजन्तु मे योगं प्रपद्ये क्षेमं च क्षेमं प्रपद्ये योगं च नमो होरातराभ्यामस्तु यानि नक्षत्राणि देव्यान्तरिक्षे अप्सु भूमौ यानि नगेषु दिक्षु प्रकल्पयंश्चन्द्रमा यान्येति सर्वाणि ममैतानि शिवानि सन्तु अष्टाविंशानि शिवानि शग्मानि सहयोगं भजन्तु मे योगं प्रपद्ये क्षेमं च क्षेमं प्रपद्ये योगं च नमो होरातराभ्यामस्तु